अलङ्कारः परिकरः ओके अलङ्कारः परिकरः साभिप्राये विशेषणे सुधांशुकलितोत्तंसः तापं हरतु वः शिवः। इदानीं परिकरालङ्कारस्य लक्षणम् उच्यते। यस्मिन् वाक्ये विशेष्यस्य विशेषणं यद्युच्यते तद्विशेषणं पुनः साभिप्रायं स्यात् तर्हि तत्र परिकरालङ्कारः भवति। कुत्र इदानीं परन्तु सर्वत्रापि इदमन्वेति तत्र सौन्दर्यं स्यात् इति। इदानीम् इदं वाक्यं वर्तते शिवः तापं हरतु। शिवः तापं हरतु। अस्माकं यः सन्तापः वर्तते तत्तापं शिवः हरतु, शिवः परिहरतु इति उच्यते। इदानीम् एतदर्थं किं क्रियते? शिवस्य किञ्चित् विशेषणं दीयते। किं तद्विशेषणं? सुधांशुकलितोत्तंसः शिवः। कीदृशः शिवः? सुधांशुकलितोत्तंसः। सुधांशुः सुधांशुश्चन्द्रमश्चन्द्रः इन्दुः कुमुदबान्धवः। सुधांशुः विदुः सुधांशुः विदुः सुधांशुः शुभ्रांशुः ओषधीशो निशापतिः इति वर्तते। सुधांशुः नाम चन्द्रः। एवञ्च अमृतकिरणाः चन्द्रे वर्तन्ते। एवञ्च सुधांशुः चन्द्रः। तेन कलितः उत्तंसः अर्थात् तेन अलङ्कृतः उत्तंसः नाम शिरः। उत्तंसः नाम शिरः अर्थात् शिवः चन्द्रं शिरसि धृतवान्। एवञ्च तत् अत्र कीदृशः शिवः इत्युच्यते? यः चन्द्रं शिरसि धृतवान् तादृशः शिवः अस्माकं सन्तापं हरतु परिहरतु इति अत्र उच्यते। एवञ्च एतत् समीचीनं भवति। कुतः एतत् समीचीनं भवति? अयं यत् अत्र यद् विशेषणं वर्तते तद्विशेषणस्य साभिप्रायत्वं वर्तते। सुधांशुकलितोत्तंसः इति उक्तम्। अमृतकिरणवान् चन्द्रः तस्य शिरसः उपरि वर्तते। एवञ्च तस्य तापहरणसामर्थ्यं वर्तते। चन्द्रः किं करोति? रात्रौ अस्माकं तापं हरति। अत एव चन्द्रः शिवस्य शिरसि वर्तते। अतः तादृशः शिवः अस्माकं तापहरणे समर्थो भवति इति यद् विशेषणम् उक्तं तस्य विशेषणस्य साभिप्रायत्वम् अत्र द्योत्यते। तदेव उच्यते विशेषणे साभिप्राये सति। साभिप्रायत्वं नाम किं? प्रकृत्यर्थ उपपादकस्य अर्थविशेषस्य व्यञ्जकत्वाभिप्रायेण प्रकृतार्थः कः? तापं हरतु इति उक्तम्। एवञ्च प्रकृतार्थ उपपादकस्य अर्थविशेषस्य व्यञ्जकत्वाभिप्रायेण अत्र विशेषणं प्रयुक्तं वर्तते। अतः विशेषणप्रयोगे सति परिकरो नाम अलङ्कारः। अत्र विशेषणे इत्येकवचनम् अविवक्षितम्। एकमेव विशेषणं देयम् इति नियमः नास्ति। विशेष्यस्य बहूनि विशेषणानि यदि भवन्ति तदापि परिकरालङ्कारः भवत्येव। एकमेव विशेषणम् इति अत्र अस्माकं विवक्षा नास्ति। व्यङ्ग्यस्य अर्थस्य वाच्यार्थं प्रति परिकरत्वात् अङ्गत्वात् परिकरालङ्कारः इति व्यवदेशः।
परिकरालङ्कारः इति कुतः उक्तम् इति चेत् अत्र व्यङ्ग्यस्य अर्थस्य वाच्यार्थं प्रति अत्र तापं हरतु, शिवः तापं हरतु, शिवः अस्माकं सन्तापं हरतु इति वाच्यार्थः वर्तते। एतादृशवाच्यार्थं प्रति व्यङ्ग्यार्थस्य परिकरत्वात्, परिकरत्वं नाम किम्? अङ्गत्वम्। अङ्गत्वात् परिकरालङ्कारः इति व्यपदेशः। इदानीं भोजनप्रसङ्गे किमुच्यते? व्यञ्जनानां सिद्धकरणे व्यञ्जनानां सिद्धीकरणे तदानीम् अयं परिकरः इति उच्यते, अर्थात् अङ्गं भवति इति अर्थः। तद्वदेव अत्र परिकरत्वात् अङ्गत्वात् परिकरालङ्कारः इति व्यपदेशः। तदेव उच्यते सुधांशुना कलितः अर्थात् कृतः उत्तंसः, सुधांशुना युक्तः उत्तंसः शिरोभूषणं येन सः सुधांशुकलितोत्तंसः कः? शिवः। वः युष्माकं तापं हरतु, दुःखं हरतु इति उदाहरणम् अत्र दत्तम्। अत्र सुधांशुकलितोत्तंसः इति विशेषणं किं करोति? प्रकृततापहरण, अत्र प्रकृत अर्थः कः? तापहरणं। तादृशप्रकृततापहरणरूप अर्थस्य उपपादकत्वेन वर्तते सुधांशुकलितोत्तंसः इति विशेषणम्। अतः एतद्विशेषणं साभिप्रायं प्रयुक्तम्। कुतः? सुधांशोः अमृतमय किरणानां किरणवान् कः? चन्द्रः। सः तस्य तापहरणसामर्थ्यम् उपपन्नम्। तद्विशिष्टश्च शिवः अस्माकं मनस्तापं हरतु इति। तापं हरतु सः चन्द्रः औष्ण्यजनिततापं हरति, स तु चन्द्रः। इदानीं तादृशचन्द्र कृतभूषणः शिवः अस्माकं तापं हरतु नाम अस्माकं आदिभौतिक आध्यात्मिक आदिदैविकादितापम् अथवा मनस्तापम् अस्माकं हरतु इत्यर्थः। एवञ्च प्रकृतार्थ उपकारकत्वम् उपस्कारकत्वं विद्यमानस्य अर्थस्य वर्तते इति अत्र लक्षणसमन्वयः सम्भवति। Where the adjectives are suggestive of a meaning, that's where the adjectives Sudhamshu Kalitottamsaha ityadayah adjectives visheshanani suggestive of a meaning, capable of sustaining or substantiating the expressed idea. The figure of speech is called Parikaralankarah. Here, Tapam Haratu Vashivaha. May Shiva, who has the moon, nectar raid, as his head ornament, remove our mental agony or mental heat. No, this is the example. Here the adjective is Sudhamshu Kalitottamsaha. So this is suggestive of the presence of nectar, which in turn supports the expressed idea of removing the mental application or mental affliction. So mental pain, mental heat. The nectar is well known to possess the power of removing tapa, and hence a reference to the helps in justifying the expressed idea of tapaharana. अतः अत्र परिकरालङ्कारः वर्तते इति उक्तम्। अलङ्कारः परिकरः
साभिप्राये विशेषणे सुधांशुकलितोत्तंसः तापं हरतु वः शिवः। वदतु भवति। अलङ्कार परिकरः। परिकर सभिप्राये विशेषणे सुधांशु सुधांशुकलितोत्तंसः कलितोत्तम तस कलि ओ कलित उत्तंसः कलितोत्तंसः कलितोत्तंस हम्म। तापं हरतु वः शिवः। तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा कुर्यां हरस्यापि पिनाकपाणेः धैर्यच्युतिं के मम धन्विनोऽन्ये। अपरम् इदम् उदाहरणं परिकरालङ्कारस्य। छन्दः कः? तव प्रसादात् कुसुमायुधोऽपि इंद्रवज्र उपेन्द्रवज्र स्यादिन्द्रवज्र यदि तौ जगोगः उपेन्द्रवज्र जतजास्ततो गौ। इंद्रवज्र अथवा उपेन्द्रवज्र। तव प्रसादात् स्यादिन्द्रवज्र यदि तौ इंद्रवज्र न भवति उपेन्द्रवज्र जतजास्ततो गौ। जगण अत्र जगणः वर्तते अतः उपेन्द्रवज्र। तव प्रजभान अतः उपेन्द्रवज्र। उपेन्द्रवज्र। तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा कुर्यां हरस्यापि पिनाकपाणेः धैर्यच्युतिं के मम धन्विनोऽन्ये। अत्र किमुच्यते? अत्र पिनाकपाणेः इति विशेषणं शिवस्य उक्तम्। एवञ्च हरस्यापि पिनाकपाणेः हरस्यापि धैर्यच्युतिं पिनाक मीन्स पिनाकपाणिः पिनाको अजगमं धनुः। पाणि धनुः पिनाकपाणिः। पिनाक इति शिवेन यद्धनुः स्वीकृतं वर्तते तस्य नामधेयं पिनाकः। अतः पिनाकपाणिः कः? शिवः। पिनाकपाणेः इति विशेषणं शिवस्य प्रबल आयुधत्वम् एवञ्च प्रबल आयुधत्वम् इति उच्यते। कुसुमायुधः इति विशेषणं मन्मथस्य निस्सार आयुधत्वं द्योतयतः। एवञ्च कुसुमायुधः इति कथनेन कुसुमानि एव आयुधानि यस्य सः कुसुमायुधः कः? मन्मथः। एवञ्च तस्य निस्सारत्वं ज्ञायते। पिनाकपाणिः इति शिवस्य विशेषणमुक्तं तेन शिवस्य प्रबल आयुधत्वम् उच्यते। तेन च कैमुत्यन्यायेन कैमुतिकन्यायेन पिनाकपाणेरपि अहं धैर्यच्युतिं कुर्याम्। मन्मथः वदति पिनाकपाणेरपि अहं धैर्यच्युतिं कुर्यां। किमुत वक्तव्यम्? अन्यधन्विनाम् इति सर्वधन्वि धैर्यभञ्जकत्वरूप सर्वधन्वि धैर्यभञ्जकत्वरूप वाच्यार्थः एव अत्र उपस्क्रियते इति परिकरालङ्कारः। सः वदति तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा। इदानीम् अत्र कुमारसम्भवे अयं श्लोकः वर्तते। कुमारसम्भवे रघुवंशस्य इदु कालिदासस्य कुमारसम्भवे अयं श्लोकः आगच्छति। शिवं प्रति वदति तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा। मधुमेव अर्थात् मधुः नाम मधु इत्यस्य वसन्तकालः इत्यर्थः। मधुमेव सहायमेकं लब्ध्वा
पिनाकपाणेः हरस्यापि अहं धैर्यच्युतिं कुर्याम् सः हरस्यापि धैर्यस्य च्युतिम् अहं कुर्याम् कर्तुम् अहं शक्नुयाम् के मम धन्विनः अन्ये अन्ये धन्विनः मम के इति सः वदति अत्र पिनाकपाणेः हरस्यापि इति इत्यत्र पिनाकपाणेः इति यद् विशेषणं तत् साभिप्रायं वर्तते एवञ्च पिनाकपाणिः पाणिः शिवः तस्यापि अहं धैर्यच्युतिम् अहं कुर्याम् इति कथनेन अन्येषां धन्विनां धैर्यच्युतिं कर्तुम् अहं समर्थः इत्यर्थस्य उपपादकत्वम् उपलभ्यते अतः ओहो हरये नमः बैटरी इज रनिंग लो अतः अत्र परिकरालङ्कारः तव प्रसादात् कुसुमायुधोऽपि सहायमेकं मधुमेव लब्ध्वा कुर्यां हरस्यापि पिनाकपाणेः धैर्यच्युतिं के मम धन्विनोऽन्ये अनन्तरं परिकराङ्कुरालङ्कारः परिकरालङ्कारः परिकराङ्कुर अलङ्कारः परिकराङ्कुरः अलङ्कारः साभिप्राये अत्र विशेषणं यदि साभिप्रायं भवति तर्हि परिकरालङ्कारः विशेष्यस्य साभिप्रायत्वे साभिप्राये विशेष्ये तु भवेत् परिकरा अंकुरः अलङ्कारः कुत्र चतुर्णां पुरुषार्थानां दाता देवश्चतुर्भुजः इति वर्तते चतुर्णां पुरुषार्थानां धर्म अर्थ काम मोक्षाख्यानां चतुर्णां पुरुषार्थानां दाता भवति कः दाता भवति चतुर्भुजः देवः चतुर्भुजः श्रीकृष्णः चतुर्णां पुरुषार्थानां दाता भवति इति अत्र उक्तम् अत्र चतुर्भुजः इति कृष्णः चतुर्भुजशब्देन उक्तः एवञ्च देवः इत्यस्य विशेषणं किं चतुर्भुजः देवः इति विशेष्यस्य साभिप्रायत्वं वर्तते चतुर्भुजः देवः इति कथनात् चत्वारः भुजाः सन्ति अतः चतुर्णां पुरुषार्थानां दाने अयं समर्थः इति ज्ञातो भवति चत्वारः भुजाः सन्ति किल एकैकस्मात् भुजात् कः किं करोति एकैकं पुरुषार्थं प्रददाति अतः चतुर्भुजः देवः चतुर्णां पुरुषार्थानां दाता इति कथने तदेव उच्यते विशेष्ये साभिप्राये सति प्रकृतार्थ संपादन समर्थ अर्थ व्यंजके सति साभिप्रायत्वं नाम किं प्रकृतार्थ संपादन समर्थ अर्थ व्यंजकः प्रकृतार्थः कः चतुर्णां पुरुषार्थानां दातृत्वं तादृश अर्थ संपादन समर्थ अर्थ व्यंजकः कः भवति चतुर्भुजः इति शब्दोक्तः चतुर्भुजत्वम् एवञ्च परिकराङ्कुरः अलङ्कारः अत्र वर्तते तदेव उच्यते चतुर्णां पुरुषार्थानां धर्मार्थकाममोक्षाणां दाता देवः चतुर्भुजः विष्णुः इत्यत्र चतुर्भुज इति विशेष्यपदं पुरुषार्थ चतुष्टयदान सामर्थ्याभिप्रायेण प्रयुक्तम् चतुर्भुजः इति कुतः उक्तम् अर्थात् पुरुषार्थ चतुष्टय दान सामर्थ्यं देवस्य विष्णोः वर्तते इत्यभिप्रायेणैव अत्र एतद्विशेषणं प्रयुक्तम् अतः परिकराङ्कुरस्य इदम् उदाहरणं भवति वेर् द चीफ् noun is used suggestive of a meaning substantiating the expressed idea
The figure of speech is Parikarankura Alankara. Here, the God with 4 hands, Vishnu, is the giver, one who gives. He is the giver of the 4 aims of life. That means 4 purusharthas of life. Is the example. Here, the chief noun is Chaturbhuja, suggests the capacity to give the 4 aims of life and thus supports the expressed idea, and hence it is Parikarankura Alankara. तत्वदेव अन्यदुक्तम् परिकराङ्कुलस्य अपरम् उदाहरणं वर्तते पणीन्द्रस्ते गुणान् वक्तुं लिखितुं हैहयादिपः द्रष्टुमाखण्डलशक्तः क्वाहं येष क्वते गुणाः कश्चन कविः राजानम् उद्दिश्य एवं वदति किं वदति तव गुणान् वक्तुं अहं कथं समर्थो भवामि तव गुणान् बहवः गुणाः त्वयि सन्ति अतः तव गुणान् वक्तुम् अहं कथं समर्थः भवेयम् कुतः उच्यते यदि भवत्सु अत्यधिकगुणाः सन्ति अतः फणीन्द्रस्ते गुणान् वक्तुं समर्थः फणीन्द्रः कः शेषः फणी नाम नागः फणी फणः नाम एतत् फणः इत्युच्यते फणी इत्यस्य फणी नाम नागः फणीन्द्रः कः शेषदेवः तस्य कति वदनानि सन्ति सहस्रवदनानि सन्ति अतः फणीन्द्रस्ते गुणान् वक्तुं समर्थः इति उक्तम् अत्र फणीन्द्रः इति विशेष्यं विशेष्यस्य साभिप्रायत्वं वर्तते अतः सः फणीनाम् इन्द्रः वर्तते गुणान् वक्तुं कुतः सहस्रवदनः सः अतः गुणान् वक्तुं सः समर्थः भवति लिखितुं हैहयादिपः हैहयादिपः कः हैहयस्य अधिपः कार्तवीर्यार्जुनः तव गुणान् लिखितुं कः समर्थो भवति हैहयादिपः कार्तवीर्यार्जुनः कुतः कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रभाक् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तत्र हैहयादिपे कति बाहवः सन्ति सहस्रबाहवः सन्ति अतः अत्यधिकान् तव गुणान् लेखितुं कः समर्थो भवति हैहयादिपः कार्तवीर्यार्जुनः द्रष्टुम् आखण्डलशक्तः आखण्डलः सहस्राक्षः रुपक्षास्तस्यतुप्रियः पुलोमजा शचीन्द्राणि नगरे त्वमरावती आखण्डलः सहस्राक्षः आखण्डलः नाम इन्द्रः इन्द्रः तव गुणान् द्रष्टुं शक्तः मम समीपे नेत्रद्वयं वर्तते अतः नाहं तव गुणान् द्रष्टुं समर्थः परन्तु इन्द्रः आकण्डलः सहस्राक्षः सः सहस्राक्षः वर्तते अतः तव गुणान् द्रष्टुं सः एव समर्थो भवति इति अत्र विशेष्यस्य साभिप्रायत्वं वर्तते अतः अत्र परिकराङ्कुरालङ्कारः तदेव उच्यते फणीन्द्रः हैहयादिप आखण्डलपदैः विशेष्यवाचकैः वेद्यमानाः अर्थाः सहस्रवदनत्व सहस्रबाहुत्व सहस्रनयनत्व रूपाः अर्थाः प्रकृत गुण वर्णन लेखन दर्शन सामर्थ्य आपादकतया प्रकृतगुणानां वर्णनं कर्तुं शक्यते शेषः प्रकृतगुणा तव गुणानां लेखनं कर्तुं शक्यते कः हैहयादिपः तद्द्रष्टुं शक्यते केन द्रष्टुं शक्यते इन्द्रेण अतः
साभिप्रायाः वर्तन्ते इति परिकराङ्कुरालङ्कारः भवेत् परिकराङ्कुरालङ्कारः वदतु कः अलङ्कारः किं वक्तव्यं? कः अलङ्कारः परिकराङ्कुर अलङ्कारः। परिकरः अङ्कुरालङ्कारः अतः किमुच्यते धन्यवादः। हरये नमः हरये नमः। Thank you, Acharya, so much.